सहसा पाण्डूनां नाशं प्रार्थयितुम् अशक्य इति मन्यमानो व्याजेन प्रार्थयिष्यामीति निश्चिन्त्य यथा अस्मद्गृहे समागतं शिष्यैः च तथैव अस्मद्ज्येष्ठभ्रातृ युधिष्ठिरस्य गृहे गन्तव्यम्। परं द्रौपदी भोजन अन्तरम् अन्यथा साखेदं प्राप्स्यतीति वरम् अयाचत। ततः तस्य उक्त्वा तथैव गतो दुर्वासा पाण्डवानां च अरण्ये भोजनाभावे भगवद उपदेशात् सूर्यप्रार्थनायां सर्वा अन्नपूर्णां स्थालीं ददत्। सूर्याः द्रौपदी भोजनात् अवद्य अक्षयम् अन्नं भविष्यति। तथा प्रभूति सा कृष्यागमनं कालम् अतिक्रम्य भुङ्क्ते एवं जाते सति पहारान्तरं द्रौपदी भोजनं योगेन ज्ञात्वा तथैव आगत। तदा पाण्डवा द्रौपदीं च सरनाशं मेनिरे तदा ध्यातकृष्ण समागतो बहिरेव द्रौपदीं दष्ट्येव ऋषिं प्रति उक्तवान् ध्यातपाक स्नानं क्रियतामिति। तथैव आवश्यकं कर्तुं दुर्वासा असीगते अन्तः प्रविष्टो भगवान् द्रौपदी वैकल्यं दृष्ट्वा कवलमात्रम् अवशिष्टे भोजने सास्याम् अपि तावशिष्टं शाकान्नं प्रास्य त्रिलोक्यमेव तृप्तिम् अकरोत्। तदा यो नो जोगोपेति यो भगवान् वनमेत्य न अस्मान् जोगोप दुर्वासा स उभयं हेतुत्वं पंचमे दुरन्तं क्रोच्यम् अस्मान् अरिविहितात् दुर्योधनेन पेषितात् यः दुर्वासा अयुक्तं ब्राह्मणम् अग्रे भुजते अस्य शाकेन सह सहितम् अन्नम् उष्णीकम् कथमत एव वा भगवदर्थं स्थापितं नियन्त्रुकत्वं हि तद उपभुज्य स्वकृत्य जुगोपेति समुदः। कथम एतावता गोपनं तत्राह यत् सलिले निमग्न ऋषि सद्यः यः पूर्वम् आवश्यकं कर्तुं गतः स सलिले निमग्न उत्थान समय त्रिलोक्यमेव तृप्तं समस्त किनुता आत्मनमिति अर्थ। सत्वमिश्र तमसा कृतमः यत् तेजसीति अथेति भिन्न प्रक्रमेण श्लोकद्वयेन द्रौपदी निमित्तं रक्षणस्य उक्तत्वात् सपौरुषभावाच्च तपहाराय केवलं सपौरुषसाध्यं चरितमिति भगवान् इति सन्तोषे वरदानं हेतुः। स्थूलप्राणी इति च विपरीते मारणहेतुः पूर्वं दुर्दर्शोऽपि महादेवो यत् तेजसा विस्मापितः न हि जीवसामर्थ्येन ब्रह्मणो विस्मयो भवेत्। तथापि स गिरिज पार्वती सहित पर्वतपुत्र हि पर्वतापि अधिकेन च पदार्थेन विस्मिता भवन्ति इति सूचितम्। अत्रापि किरात अर्जुन कथा अनुसन्धेय परीक्षार्थं समागतो महादेव सर्ववृत्तो आद्यपायनं रूपं चिह्नं सहितम् अस्य अर्जुनस्य चिह्न प्रदर्शनार्थं पार्वतीमपि आनीतवान्। ततः शास्त्रार्थ मुष्टिबाहु युद्धेषु समाप्तेषु मल्लयुद्धेन स्वयं भूमौ पतित्वात् स्वोपरि पतित्वात् अर्जुन पुष्टस्य चिह्ने पार्वता दष्टे दंपत्यो हास्यं मुखम् अवलोक्य भीतो अर्जुन स्तोत्रं कृतवान्। तदा पीतो महादेव पाशुपतास्त्रं दत्तवान् मे मह्यम् अन्यपि इन्द्रियादय तदानीं समागत्य स्वशास्त्राणि दत्तवन्तः चकरात् शत्रुजयश्च किञ्च तस्य अस्त्रस्य प्रयोजन सिद्ध्यर्थं महेन्द्र प्रस्थितम् आमं प्रार्थनया तेनेव नीतो महेन्द्र भवने वर्षपञ्चकम् इन्द्रासनस्य अर्धमहत्व इन्द्रोपवेशनं भगादि अधिकं शरीरान्तरोऽपि उपभोगम् अमुनेव कलेवरेण तेजोमयेन प्राप्तवान् अस्मि इति अर्थः। अत्रापि तयं प्राप्तं महादेव सन्तोषः अस्त्र प्राप्ति इन्द्रासन प्राप्ति तमो मिश्र तमसा कृत्यमाह तत्र वेति ततेव स्वर्ग एव विहरतो मे भुजदण्डयुग्मं स्वयं चतुर्भुजापि केचन अधिक पूजा केचन अतोऽपि अधिक पूजा आश्रयेण हेतु गाण्डीवं लक्षणम् इति। गाण्डीवं लक्षणं चिह्नं यस्य अनेन उभयो चिह्नता युद्ध धनुष्टंकारं सञ्जीकरणादो हस्तद्वयं सकृतमिति ज्ञापितम् न च एतावता कार्यं सिद्ध्यति। ममे इन्द्रपुत्रत्वात् बलस्य वायुजन्यत्वात् गाण्डीवस्य च आग्नेयवत्वात् इन्द्रादीनां मूलभूतानाम् एव तत्र सत्त्वादि हेतुअन्तरं वक्तव्यम् इति आकांक्षमः
यद अनुभावितमिति आज मिलेति वैकल्य भावाय सही त्रिभिः पुरुषैः स मुक्तः तमसा मिलितं तमसा वञ्चनस्य अभिप्रेतत्वात् उपकार समाप्तमेव कारणं गुण निरूपणामः तेन अहमिति मोक्षहेतु पुरुषेणेति ब्रह्मांड विग्रहत्वात् रोगनाशे औषध त्यागवत् तेजो अपरणे अपि भगवतो व्यापकत्वात् ज्ञान द्वारा मोक्षं दास्यति न अनाप्तत्वमिति भूमेति वस्तुतस्तु यह तेजसा नुपसिरो अंग्री श्लोकावत् प्रत्यास्थ यो नो जोगोपेति इत्यपि विहितो अर्जुन विषयत्वभावात् कुसृष्टत्वाच्च अतः सत्वरजतमोभिरेव श्लोकतया प्रतिपादे भगवच्चरित्रम् उक्तवान् मोक्ष चतुर्थे प्रतिपाद्यते लोकतया जयसेव अभिष्टत्वात् दैत्यजय साधन प्राप्त निरूपणमपि भोगस्य प्रदान्यात् स एव निरूपितः अर्थात् निरूपितोऽपि उपसंहारे अनुवदनं वन्कृतत्वज्ञापनाय महात्मज्ञापनाय दोषाभावे सहितं दैन्येन अपि विमिश्रितं प्रश्न महात्म विज्ञानं सर्वथा मुक्तिदायकम् इति निश्चय अतो महात्म ज्ञापनं तिभिश्च दोषाभाव द्वयेन दैन्यमिति च अंतर्वयि साधन हरणादिति युक्तम् उत्प्रक्ष्यामः तमो मिश्र रजसा चरितमः यद बांधव इति हेतुत्वेन कारणं वा यस्य भगवतो बांधवः भगवत बंधुत्वं एवं भजनं सानिध्यात् आद्य भावे अपि कुरुबलाद् अधिक अंतरणं सेनया नित्यनूतनत्वाय अब्धित्वम् अनंत पारमिति देश काल नवचिन्नं ततत अवद्या इति च काल नवचिन्नत्वा अनुलग्ना इति च देशान् नवचिन्नता तत एक आशाय